राम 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 सर्वेभ्यः, नमो नमः। सर्वेभ्यः स्वागतं व्याहरामि। ऐ वेल्कम् यू आल् टु क्लास् नम्बर् 14 आफ् लर्न् टु चाण्ट् श्री शङ्कर दिग्विजयसार। लैक् आल्वेस् लेट् अस् बिगिन् अवर् क्लास् बै डूयिङ्ग् द सल्युटेशन्स् टु द गुरु परम्परा, ग्रन्थकर्तास्, अवर् गुरुस् एण्ड् शङ्कराचार्य। गुरुरेव गतिर्गुरुमेव भजे, गुरुणैव सहास्मि नमो गुरवे। न गुरोः परमं शिशुरस्मि गुरोः, मतिरस्ति गुरौ मम पाहि गुरो। आपादमौलिपर्यन्तं गुरूणामाकृतिं स्मरेत्, तेन विघ्नाः प्रणश्यन्ति, सिद्ध्यन्ति च मनोरथाः। ध्यानमूलं गुरोर्मूर्तिः, पूजामूलं गुरोः पदं, मन्त्रमूलं गुरोर्वाक्यं, मोक्षमूलं गुरोः कृपा। शङ्कारूपेण मच्चित्तं पङ्कीकृतमभूद्यया, किङ्करी यस्य सामाय शङ्कराचार्यमाश्रये। सो फार् वि हेड् लर्न्ड् श्लोकास् टिल् 91, लेट् अस् कण्टिन्यू फ्रम् 92. द वर्ड्स् इन् दिस् श्लोक आर् भवादृशां दर्शनमेव लोके विशेषतः अस्मिन् समये दुरापम्, विशेषतोऽस्मिन् विशेषतोऽस्मिन्, सो देर् आर् टु शकारास् दट् विल् हव् टु फोकस् एण्ड् प्रनौन्स्. पुरार्जितैः पुण्यचयैः कथञ्चित् त्वमद्य मे दृष्टिपथं गतो भूः. फ्यू सन्धि पॉइंट्स्. भवादृशानं पुरार्जितैः पुण्यैः पुण्यचयैः कथञ्चित् एण्ड् देन् दृष्टिपथं गतो भूः. So this will be changed to the fifth letter of Kavarga. So these are the sandhi points that we'll have to remember. Okay, Prithvi, please repeat after me. Bhavadrisham. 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 दर्शनमेव लोके, दर्शनमेव लोके, दर्शनमेव लोके. विशेषतोऽस्मिन्, विशेषतोऽस्मिन्, विशेषतोऽस्मिन्. समये दुरापम्, समये दुरापम्, समये दुरापम्. पुरार्जितैः, पुरार्जितैः, पुरार्जितैः. पुण्यचयैः, पुण्यचयैः, पुण्यचयैः. कथञ्चित्, कथञ्चित्, कथञ्चित्. त्वमद्य मे, त्वमद्य मे, त्वमद्य मे. दृष्टिपथं, दृष्टिपथं, दृष्टिपथं. गतो भूः, गतो भूः, गतो भूः. भवादृशान् दर्शनमेव लोके, भवादृशान् दर्शनमेव लोके, भवादृशान् दर्शनमेव लोके. विशेषतोऽस्मिन्, विशेषतोऽस्मिन्, विशेषतोऽस्मिन्. समये दुरापम्,
समये दुरापम समये दुरापम पुरार्जितैः पुण्यचयैः पुरार्जितैः पुण्यचयैः पुरार्जितैः पुण्यचयैः कथञ्चित् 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 त्वमद्यमे त्वमद्यमे दृष्टिपथङ्गतो भूः दृष्टिपथङ्गतो भूः दृष्टिपथङ्गतो भूः भवादृशान् दर्शनमेव लोके भवादृशान् दर्शनमेव लोके भवादृशान् दर्शनमेव लोके विशेषतोऽस्मिन् समये दुरापम् विशेषतोऽस्मिन् समये दुरापम् विशेषतोऽस्मिन् समये दुरापम् पुरार्जितैः पुण्यचयैः कथञ्चित् पुरार्जितैः पुण्यचयैः कथञ्चित् पुरार्जितैः पुण्यचयैः कथञ्चित् कथञ्चित् त्वमद्य मे दृष्टिपथङ्गतो भूः त्वमद्य मे दृष्टिपथङ्गतो भूः त्वमद्य मे दृष्टिपथङ्गतो भूः उत्तमं प्लीज रिपीट इट ट्वाइस भवादृशान् दर्शनमेव लोके विशेषतोऽस्मिन् समये दुरापम् पुरार्जितैः पुण्यचयैः कथञ्चित् त्वमद्य मे दृष्टिपथङ्गतो भूः भवादृशान् दर्शनमेव लोके विशेषतोऽस्मिन् समये दुरापम् पुरार्जितैः पुण्यचयैः कथञ्चित् त्वमद्य मे दृष्टिपथङ्गतो भूः उत्तमम् So, so far in the previous class, we had seen that Shankaracharya would come to Prayaga and there he will meet Kumarila Bhatta. So at that time, Kumarila will reply saying this, at a time like this, it is indeed a fortunate to have the darshana of one such as you, a rare occurrence at any time. It is only because of my amassing punya across many lives that you have entered my sight. This is what he will tell to Shankaracharya. We'll go to the next shloka. The words in this are Nirvyaja Karunya Muhurtamatram Atratvaya Bhavyamaham Tu Yavat Yogindra Hrit Pankaja Bhagyametat Tyajami Asun Tyajamyasun Rupam Avekshamanaha. These are the words in this shloka. The sandhi points bhavyamaham tu bhavyamaham tu it will become so apart from that everything else is highlighted already I request Anilima to repeat the shloka after me namaskaram namaste nirvyaja karunya nirvyaja karunya निर्व्याज कारुण्य मुहूर्तमात्रम् अत्रत्वया भाव्यमहन्तु यावत् योगीन्द्र हृत्पंकज
भाग्यमेतत् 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 त्यजाम्यसून् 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 रूपमवेक्षमाणः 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 निर्व्याजकारुण्यमुहूर्तमात्रम् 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 अत्र त्वया भाव्यमहन्तु यावत् अत्र त्वया भाव्यमहन्तु यावत् अत्र त्वया भाव्यमहन्तु यावत् योगीन्द्रहृत्पङ्कजभाग्यमेतत् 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 त्यजाम्यसून् रूपमवेक्षमाणः यजाम्यसून् रूपमवेक्षमाणः यजाम्यसून् रूपमवेक्षमाणः निर्व्याजकारुण्यमुहूर्तमात्रम् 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 अत्र त्वया भाव्यमहन्तु यावत् अत्र त्वया भाव्यमहन्तु यावत् अत्र त्वया भाव्यमहन्तु यावत् योगीन्द्रहृत्पङ्कजभाग्यमेतत् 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 त्यजाम्यसून् रूपमवेक्षमाणः त्यजाम्यसून् रूपमवेक्षमाणः त्यजाम्यसून् रूपमवेक्षमाणः उत्तमं प्लीज रिपीट इट ट्वाइस निर्व्याजकारुण्यमुहूर्तमात्रम् अत्र त्वया भाव्यमहन्तु यावत् योगीन्द्रहृत्पङ्कजभाग्यमेतत् त्यजाम्यसून् रूपमवेक्षमाणः निर्व्याजकारुण्यमुहूर्तमात्रम् अत्र त्वया भाव्यमहन्तु यावत् योगीन्द्रहृत्पङ्कजभाग्यमेतत् त्यजाम्यसून् रूपमवेक्षमाणः उत्तमम् उत्तमं धन्यवादाः सो ही अगेन् कण्टिन्यूस् टेलिङ्ग् ओ प्लेन्ली द मर्सिफुल् वन् प्लीज् स्टे हियर् फार् वन् मुहूर्त सो एस् ऐ डै ऐ केन् सी यू सी युवर् फार्म् अ सैट् विच् इवन् द लार्ड्स् आफ् द योगा योगीन्द्र हृत्पङ्कज भाग्यम् आर् रेर्ली प्रिविलेज् टु इवन् सी द नेक्स्ट् श्लोक द वर्ड्स् आर् इति ऊचिवांसम् इत्यूचिवांसम् इममिद्ध सुखप्रकाशं ब्रह्मोपदिश्य बहिरन्तरपास्तमोहं बहिः अन्तः अपास्तमोहं तन्वन् दयानिधिरसौ तरसाभ्रमार्गात् श्रीमण्डनस्य निलयं स इयेष गन्तुम् दीस् आर् द वर्ड्स् पृथ्वी प्लीस् रिपीट् आफ्टर् मी इत्योचिवांसम् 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 इममिद्ध सुखप्रकाशम् इममिद्ध सुखप्रकाशम् इममिद्ध सुखप्रकाशम् ब्रह्मोपदिश्य
ब्रह्मोपदिश्य ब्रह्मोपदिश्य बहिरन्तरपास्तमोहम् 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 तन्वन्दयानिधिरसौ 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 तरसाभ्रमार्गात् तरसाभ्रमार्गात् श्रीमण्डनस्य निलयम् श्रीमण्डनस्य निलयम् श्रीमण्डनस्य निलयम् स इयेष गन्तुम् स इयेष गन्तुम् स इयेष गन्तुम् इत्योचिवांसमिममिद्धसुखप्रकाशम् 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 ब्रह्मोपदिश्य बहिरन्तरपास्तमोहम् ब्रह्मोपदिश्य बहिरन्तरपास्तमोहम् ब्रह्मोपदिश्य बहिरन्तरपास्तमोहम् तन्वन्दयानिधिरसौ तरसाभ्रमार्गात् तन्वन्दयानिधिरसौ तरसाभ्रमार्गात् तन्वन्दयानिधिरसौ तरसाभ्रमार्गात् श्रीमण्डनस्य निलयं सैयेष गन्तुम् श्रीमण्डनस्य निलयं सैयेष गन्तुम् श्रीमण्डनस्य निलयं स इयेष गन्तुम् इत्योचिवांसमिममिद्धसुखप्रकाशम् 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 ब्रह्मोपदिश्य बहिरन्तरपास्तमोहम् ब्रह्मोपदिश्य बहिरन्तरपास्तमोहम् ब्रह्मोपदिश्य बहिरन्तरपास्तमोहम् तन्वन्दयानिधिरसौ तरसाभ्रमार्गात् तन्वन्दयानिधिरसौ तरसाभ्रमार्गात् तन्वन्दयानिधिरसौ तरसाभ्रमार्गात् श्रीमण्डनस्य निलयं स इयेष गन्तुम् श्रीमण्डनस्य निलयं स इयेष गन्तुम् श्रीमण्डनस्य निलयं स इयेष गन्तुम् उत्तमं प्लीज रिपीट इट ट्वाइस इत्योचिवांसमिममिद्धसुखप्रकाशम् ब्रह्मोपदिश्य बहिरन्तरपास्तमोहम् तन्वन्दयानिधिरसौ तरसाभ्रमार्गात् श्रीमण्डनस्य निलयं स इयेष गन्तुम् इत्योचिवांसमिममिद्धसुखप्रकाशम् ब्रह्मोपदिश्य बहिरन्तरपास्तमोहम् तन्वन्दयानिधिरसौ तरसाभ्रमार्गात् श्रीमण्डनस्य निलयं स इयेष गन्तुम् उत्तमं धन्यवादाः द आल् मर्सिफुल् वर्ल्ड् प्रीचर् द जगद्गुरु गेव् द उपदेशम् आफ् द सेल्फ़् ब्रिलियण्ट् Supreme Soul to Kumarila and removed his external and internal darkness and desired to reach the house of Sri Mandara Mishra at once by the aerial route. So this will be an important and an interesting episode
the one which is always told, the debate between the Mandala Mishra and Shankaracharya. The next shloka, atha pratasthe bhagavan prayagat tam mandanam panditam ashujetum gachan swasritya puramaluloke mahishmatim mandana manditam saha. These are the words, few sandhi points. Tam mandanam becomes tan mandanam. And then Mahishmatim Mandanam Pandita. So other places it's all the same. Nilima, please repeat after me. Athapratasthe. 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 Bhagavan Prayagat. Bhagavan Prayagat. Bhagavan Prayagat. Tanmandanam. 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 Panditamashujetum. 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 Gachan Swasritya. Gachan Swasritya. Gachan Swasritya. Puramalu Loke. Puramalu Loke. Puramalu Loke. Mahishmatim. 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 Mandana Manditam Saha. Mandana Manditam Saha. Mandana Manditam Saha. Atha Pratasthe Bhagavan Prayagat. Atha Pratasthe Bhagavan Prayagat. Atha Pratasthe Bhagavan Prayagat. Tanmandanam Panditamashujetum. Tanmandanam Panditamashujetum. Tanmandanam Panditamashujetum. Gachan Swasritya Puramalu Loke. Gachan Swasritya Puramalu Loke. Gachan Swasritya Puramalu Loke. Gachan Swasritya Puramalu Loke. Okay, the second time you recited correctly. Swasritya is Dirgha. Swasritya Puramalu Loke. It's okay. Mahishmatim Mandana Manditam Saha. Mahishmatim Mandana Manditam Saha. Mahishmatim Mandana Manditam Saha. Atha Pratasthe Bhagavan Prayagat. Atha Pratasthe Bhagavan Prayagat. Atha Pratasthe Bhagavan Prayagat. Tanmandanam Panditamashujetum. Tanmandanam Panditamashujetum. Tanmandanam Panditamashujetum. Gachan Swasritya Puramalu Loke. Gachan Swasritya Puramalu Loke. Gachan Swasritya Puramalu Loke. Mahishmatim Mandana Manditam Saha. Mahishmatim Mandana Manditam Saha. Mahishmatim Mandana Manditam Saha. Uttamam, please repeat it twice. Atha Pratasthe Bhagavan Prayagat. Tanmandanam Panditamashujetum.
गच्छन् स्वसत्या पुरमालुलोके माहिष्मतीं मण्डनमण्डितां सह अथ प्रतस्थे भगवान् प्रयागात् तन्मण्डनं पण्डितमाशु जेतुं गच्छन् स्वसृत्या पुरमालुलोके माहिष्मतीं मण्डनमण्डितां सह उत्तमम्. Okay. So then Sri Shankara, the great teacher, went by the air route, desirous of meeting Mandana Mishra, and reached the town Mahishmati, which was adorned by its occupant Mandana Mishra. Mahishmatim Mandana Manditam Saha. It was adorned by Mandana Mishra. Let us see what happens next. प्रफुल्ल राजीव वने विहारी तरंग रिंगत कण शीकरार्द्रः रेवा मरुत्कंपित सालमालः श्रमापहृत भाष्यकृतं सिशेवे. दीस आर द वर्ड्स. पृथ्वी प्लीज रिपीट आफ्टर मी. प्रफुल्ल राजीव वने विहारी प्रफुल्ल राजीव वने विहारी प्रफुल्ल राजीव वने विहारी तरंग रिंगत कण तरंग रिंगत कण तरंग रिंगत कण शीकरार्द्रः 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 रेवा मरुत्कंपित रेवा मरुत्कंपित सालमालः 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 श्रमापहृत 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 भाष्यकृतं सिशेवे भाष्यकृतं सिशेवे भाष्यकृतं सिशेवे प्रफुल्ल राजीव वने विहारी प्रफुल्ल राजीव वने विहारी प्रफुल्ल राजीव वने विहारी तरंग रिंगत कण शीकरार्द्रः तरंग रिंगत कण शीकरार्द्रः तरंग रिंगत कण शीकरार्द्रः रेवा मरुत्कंपित सालमालः रेवा मरुत्कंपित सालमालः रेवा मरुत्कंपित सालमालः श्रमापहृद् भाष्यकृतं सिशेवे श्रमापहृद् भाष्यकृतं सिशेवे श्रमापहृद् भाष्यकृतं सिशेवे प्रफुल्ल राजीव वने विहारी प्रफुल्ल राजीव वने विहारी प्रफुल्ल राजीव वने विहारी तरंग रिंगत कण शीकरार्द्रः तरंग रिंगत कण शीकरार्द्रः तरंग रिंगत कण शीकरार्द्रः रेवा मरुत्कंपित सालमालः रेवा मरुत् कंपित सालमालः रेवा मरुत्कंपित सालमालः श्रमापहृद् भाष्यकृतं सिशेवे श्रमापहृद् भाष्यकृतं सिशेवे श्रमापहृद् भाष्यकृतं सिशेवे उत्तमम्. प्लीज रिपीट इट ट्वाइस.
प्रफुल्ल राजीव मने विहारी तरंग रिंगत कण शीकराद्रह रेवा मरुत कंपित सालमालह श्रमापहृत भाष्य कृतम शिशवे प्रफुल्ल राजीव मने विहारी तरंग रिंगत कण शीकराद्रह रेवा मरुत कंपित सालमालह श्रमापहृत भाष्य कृतम शिशवे उत्तमम्। The cool breezes of the river Reva, which is decorated by the groves of blooming lotus, which makes the tall trees on the river banks sway, blew and sprayed water on the commentator or the Bhashyakrit, that is the Shankara, refreshing him. So he had a tiring journey from Prayagraj to Mahishmati through the airway, and the nature was refreshing him after this long journey. The next shloka. तस्मिन् स विश्रम्य कृतान्हिकस्सन् खस्वस्तिकारोहण शालिनीने गच्छन्नसौ मण्डनपण्डितौ कः दासीस्तदीयाः स ददर्श मार्गे। फ्यू संधि पॉइंट्स हियर। कृतान्हिकस्सन् देयर विल बी अ द्वित्व ऑफ सकारा and then tadiyasa again here also tadiyasa dadarsha marge and one important point to note in this particular shloka again here is kritanhikasan so though we write hakara first and then nakara based on the practice and the right way to pronounce this particular word is kritanhikas so first we will have to tell na and then ha Nilima please repeat after me तस्मिन् स विश्रम्य तस्मिन् स विश्रम्य तस्मिन् स विश्रम्य कृतान्हिकस्सन् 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 अगेन सो हियर सिंस इट इज ending word sun so we will have to little bit give stress on nakara but even otherwise also it should be fine kritanhikasan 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 khasvastikarohana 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 shalinine मंडन पंडितौ कः मंडन पंडितौ कः मंडन पंडितौ कः दासीस्तदीयाः दासीस् सददर्श मार्गे सददर्श मार्गे सददर्श मार्गे तस्मिन् स विश्रम्य कृतान्हिकस्सन् तस्मिन् स विश्रम्य कृतान्हिकस्सन् तस्मिन् स विश्रम्य कृतान्हिकस्सन् खस्वस्तिकारोहणशालिनीने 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 गच्छन्नसौ मण्डनपण्डितौ कः गच्छन्नसौ मंडन पंडितौ कः गच्छन्नसौ मंडन पंडितौ कः दासीस्तदीयास्स ददर्श मार्गे दासीस्तदीयास्स ददर्श
सदर्शमार्गे दासीस्तदीया सदर्शमार्गे तस्मिन् स विश्रम्य कृतान् हि कस्सन् तस्मिन् स विश्रम्य कृतान् हि कस्सन् तस्मिन् स विश्रम्य कृतान् हि कस्सन् खस्वस्तिकारोहणशालिनीने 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 गच्छन्नसौ मण्डनपण्डितौकः गच्छन्नसौ मण्डनपण्डितौकः गच्छन्नसौ मण्डनपण्डितौकः दासीस्तदीयाः सददर्शमार्गे दासीस्तदीयाः सददर्शमार्गे दासीस्तदीयाः सददर्शमार्गे उत्तमम् प्लीज रिपीट इट ट्वाइस तस्मिन् स विश्रम्य कृतान् हि कस्सन् खस्वस्तिकारोहणशालिनीने गच्छन्नसौ मण्डनपण्डितौकः दासीस्तदीया सददर्शमार्गे तस्मिन्न विश्रम्य कृतान् हि कस्सन् खस्वस्तिकारोहणशालिनीने गच्छन्नसौ मण्डनपण्डितौकः दासीस्तदीया सददर्शमार्गे उत्तमम् धन्यवादाः Shankara rested in the park and at sunrise performed his daily duties. Kritan hikaha san. Going to the mansion of Mandana Mishra, he met some of his maidservants in the street. The next shloka. Kutralayaha Mandana Panditasya ityetaha sapaprachha jalaya gantrihi ताश्चापि दृष्ट्वा अद्भुतशङ्करं तं सन्तोषवत्यो ददुरुत्तरं स्म दीस् आर् द वर्ड्स् सो इफ् यु नोट् इन् द फस्ट् पाद पण्डितस्येत्येताः वि विल् हाव् टु टेल् इट् टुगेदर् सो देट् देल् बि नो छन्दोभङ्ग अदर्वैस् देल् बि वन् एक्स्ट्रा लेटर् फार् द सेकेण्ड् पाद सो बट् वैल् टीचिङ्ग् ऐ विल् स्प्लिट् इट् अण्ड् टीच् एण्ड् देन् ऐ विल् टेल् इट् टुगेदर् एस् वेल् So one point to note here is Shankarantam. And here Ityetasa. Prithvi, please repeat after me. Kutralayo. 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 Mandana Panditasya. Mandana Panditasya. मण्डन पण्डितस्य इत्येतास्स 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 पप्रच्छ जलाय गन्त्रीः पप्रच्छ जलाय गन्त्रीः पप्रच्छ जलाय गन्त्रीः ताश्चापि दृष्ट्वा ताश्चापि दृष्ट्वा ताश्चापि दृष्ट्वा अद्भुतशङ्करन्तम् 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 सन्तोषवत्यः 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 ददुरुत्तरं स्म ददुरुत्तरं स्म ददुरुत्तरं स्म कुत्रालयो मण्डनपण्डितस्य कुत्रालयो मण्डनपण्डितस्य कुत्रालयो मण्डनपण्डितस्य इत्येतास्स पप्रच्छ इत्येतास्स पप्रच्छ इत्येतास्स पप्रच्छ
जलाय गन्त्रीः जलाय गन्त्रीः जलाय गन्त्रीः ताश्चापि दृष्ट्वाद्भुत शङ्करन्तम् ताश्चापि दृष्ट्वाद्भुत शङ्करन्तम् ताश्चापि दृष्ट्वाद्भुत शङ्करन्तम् सन्तोषवत्यो ददुरुत्तरं स्म सन्तोषवत्यो ददुरुत्तरं स्म सन्तोषवत्यो ददुरुत्तरं स्म कुत्रालयो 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 मण्डनपण्डितस्येत्येतास्सपप्रच्छ मण्डनपण्डितस्येत्येताः सपप्रच्छ मण्डनपण्डितस्येत्येताः सपप्रच्छ जलाय गन्त्रीः जलाय गन्त्रीः जलाय गन्त्रीः कुत्रालयो मण्डनपण्डितस्येत्येताः सपप्रच्छ जलाय गन्त्रीः कुत्रालयो मण्डनपण्डितस्येत्येताः सपप्रच्छ जलाय गन्त्रीः कुत्रालयो मण्डनपण्डितस्येत्येताः सपप्रच्छ जलाय गन्त्रीः ताश्चापि दृष्ट्वाद्भुत शङ्करन्तम् ताश्चापि दृष्ट्वाद्भुत शङ्करन्तम् ताश्चापि दृष्ट्वाद्भुत शङ्करन्तम् सन्तोषवत्यो ददुरुत्तरं स्म सन्तोषवत्यो ददुरुत्तरं स्म सन्तोषवत्यो ददुरुत्तरं स्म उत्तमं प्लीज रिपीट इट ट्वाइस कुत्रालयो मण्डनपण्डितस्येत्येताः सपप्रच्छ जलाय गन्त्रीः ताश्चापि दृष्ट्वाद्भुत शङ्करन्तम् सन्तोषवत्यो ददुरुत्तरं स्म कुत्रालयो मण्डनपण्डितस्येत्येताः सपप्रच्छ जलाय गन्त्रीः ताश्चापि दृष्ट्वाद्भुत शङ्करन्तम् सन्तोषवत्यो ददुरुत्तरं स्म उत्तमम् So Shankara, seeing the maid servants, he will ask. He asked the women who were going to fetch water, "Where is the house of Mandana Pandita?" On seeing the wondrous Shankara, they gladly replied so. Let us see what they will reply. The words in this shloka are the set of next three shlokas. This shloka and the next two shlokas are almost the same except for the first line. Swatah pramanam paratah pramanam hirangana yatra giram giranti dwarastha nidantara sanniruddhaha janihi tanmandana panditaukaha. These are the words. Few sandhi points. Swatah pramanam paratah pramanam here also. Paratah pramanam hirangana yatra Girangiranti, the fifth letter of Kavarga. And then we can tell the shloka. Prithvi, please repeat after me. Swatah pramanam. Swatah pramanam. Swatah pramanam. Paratah pramanam. Paratah pramanam. Paratah pramanam. Kirangana-yatra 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 Girangiranti Girangiranti
गिरंगिरन्ति द्वारस्थ नीडांतर द्वारस्थ नीडांतर द्वारस्थ नीडांतर सन्निरुद्धाः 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 जानीहि तन्मंडन पंडितौकः जानीहि तन्मंडन पंडितौकः जानीहि तन्मंडन पंडितौकः स्वतः प्रमाणं परतः प्रमाणं स्वतः प्रमाणं परतः प्रमाणं स्वतः प्रमाणं परतः प्रमाणं कीरांगना यत्र गिरंगिरन्ति कीरांगना यत्र गिरंगिरन्ति कीरांगना यत्र गिरंगिरन्ति द्वारस्थ नीडांतर सन्निरुद्धाः द्वारस्थ नीडांतर सन्निरुद्धाः द्वारस्थ नीडांतर सन्निरुद्धाः जानीहि तन्मंडन पंडितौकः जानीहि तन्मंडन पंडितौकः जानीहि तन्मंडन पंडितौकः स्वतः प्रमाणं परतः प्रमाणं स्वतः प्रमाणं परतः प्रमाणं स्वतः प्रमाणं परतः प्रमाणं कीरांगना यत्र गिरंगिरन्ति कीरांगना यत्र गिरंगिरन्ति कीरांगना यत्र गिरंगिरन्ति द्वारस्थ नीडांतर सन्निरुद्धाः द्वारस्थ नीडांतर सन्निरुद्धाः द्वारस्थ नीडांतर सन्निरुद्धाः जानीहि तन्मंडन पंडितौकः जानीहि तन्मंडन पंडितौकः जानीहि तन्मंडन पंडितौकः प्लीज रिपीट इट ट्वाइस स्वतः प्रमाणं परतः प्रमाणं कीरांगना यत्र गिरंगिरन्ति द्वारस्थ नीडांतर सन्निरुद्धाः जानीहि तन्मंडन पंडितौकः स्वतः प्रमाणं परतः प्रमाणं कीरांगना यत्र गिरंगिरन्ति द्वारस्थ नीडांतर सन्निरुद्धाः जानीहि तन्मंडन पंडितौकः उत्तमम् द विमेन रिप्लाई to Shankara, when you see a house where the parrots in cages hanging outside the door argue, it is authoritative in itself, or its authority depends on another, then you know that that is the house of Mandana Pandita. With these shlokas, what the Kavi is trying to tell is, at the residence of Mandana Mishra, there used to be the Vada Vivada or the debates happening always, and even the parrots of that house also had learnt the key or the Siddhanta Vakyas of various schools of thoughts, and they used to always utter the same. Let us go to the next shloka. So as I said, except the first line or the first pada, the remaining three are the same. First one, I'll just read out the words. Phalapradam karma phalapradojaha कीरांगना यत्र गिरंगिरन्ति द्वारस्थ नीरांतर सन्निरुद्धाः जानीहि तन्मंडन पंडितौकः पृथ्वी प्लीज रिपीट आफ्टर मी फलप्रदं कर्म फलप्रदं कर्म
फलप्रदं कर्म फलप्रदोजः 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 कीरांगना यत्र गिरंगिरन्ति कीरांगना यत्र गिरंगिरन्ति कीरांगना यत्र गिरंगिरन्ति द्वारस्थ नीडांतर सन्निरुद्धाः द्वारस्थ नीडांतर सन्निरुद्धाः द्वारस्थ नीडांतर सन्निरुद्धाः जानीहि तन्मंडन पंडितौकः जानीहि तन्मंडन पंडितौकः जानीहि तन्मंडन पंडितौकः फलप्रदं कर्म फलप्रदोजः फलप्रदं कर्म फलप्रदोजः फलप्रदं कर्म फलप्रदोजः The remaining you can tell. कीरांगना यत्र गिरंगिरन्ति द्वारस्थ नीडांतर सन्निरुद्धाः जानीहि तन्मंडन पंडितौकः फलप्रदं कर्म फलप्रदोजः कीरांगना यत्र गिरंगिरन्ति द्वारस्थ नीडांतर सन्निरुद्धाः जानीहि तन्मंडन पंडितौकः फलप्रदं कर्म फलप्रदोजः कीरांगना यत्र गिरंगिरन्ति द्वारस्थ नीडांतर सन्निरुद्धाः जानीहि तन्मंडन पंडितौकः उत्तमम् सो अगेन दे आंसर When you see a house where the parrots in the cages hanging outside the house or outside the door argue, karma causes its own results and other argue, the results of karma are granted. Know that it is the house of Mandana Pandita. We'll go to the next shloka. Again here, the first pada itself. Jagat Dhruvam Syat, Jagat Adhruvam Syat. Remaining all, it's the same. Kirangana Yatra Giram Giranti. द्वारस्थ नीडांतर सन्निरुद्धाः जानीहि तन्मंडन पंडितौकः पृथ्वी रिपीट आफ्टर मी जगद्ध्रुवं स्यात् जगद्ध्रुवं स्यात् जगद्ध्रुवं स्यात् जगदध्रुवं स्यात् जगदध्रुवं स्यात् जगदध्रुवं स्यात् जगद्ध्रुवं स्यात् जगदध्रुवं स्यात् जगद्ध्रुवं स्यात् जगदध्रुवं स्यात् जगद्ध्रुवं स्यात् जगदध्रुवं स्यात् प्लीज टेल द श्लोक ट्वाइस जगद्ध्रुवं स्यात् जगदध्रुवं स्यात् कीरांगना यत्र गिरंगिरन्ति द्वारस्थ नीडांतर सन्निरुद्धाः जानीहि तन्मंडन पंडितौकः जगद्ध्रुवं स्यात् जगदध्रुवं स्यात् कीरांगना यत्र गिरंगिरन्ति द्वारस्थ नीडांतर सन्निरुद्धाः जानीहि तन्मंडन पंडितौकः उत्तमम् अगेन दे से व्हेन यू सी अ हाउस वेयर द पैरट्स इन द केजेस हैंगिंग आउटसाइड बाय द डोर आर्ग्यू द वर्ल्ड इज परमानेंट जगत ध्रुवम स्यात् एंड द वर्ल्ड इज इंपरमानेंट जगत अध्रुवम स्यात् नो दैट इट इज द हाउस ऑफ मंडन पंडित So, an adjective that is used here is Kiranganaha. So, it is the she parrots or the female parrots which were hanging by outside of the door of the house of Mandana Mishra.
we'll go to the next shloka. The words are pitva tadukti ratha taduktihi atha tasya gehat gatva bahihi sadma kavata guptam durvesham alochya sa yoga shaktya vyomadhvana avatarat anganantaha vyomadhvana avatarat anganantaha. That will be the word. Few sandhi points here. Bahissadma, bahihi sadma, bahissadma. Neelima, please repeat after me. Namaskar Mahoday. Pitva tadukti ratha. Pitva tadukti ratha. Pitva tadukti ratha. Tasya gehat. Tasya gehat. Tasya gehat. Gatva bahissadma. Gatva bahissadma. Gatva bahissadma. Kavata guptam. Kavata guptam. Kavata guptam. Durvesha malochya. Durvesha malochya. Durvesha malochya. Sayoga shaktya. Sayoga shaktya. Sayoga shaktya. Vyomadhvana. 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 Avataradanganantaha. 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 Pitvata dukti ratha tasya gehat. Pitvata dukti tiratha tasya gehat. Pitva tadukti ratha tasya gehat. Gatva bahissadma kavata guptam. Gatva bahissadma kavata guptam. Gatva bahissadma kavata guptam. Durvesha malochya sa yoga shaktya. Durvesha malochya sa yoga shaktya. Durvesha malochya sa yoga shaktya. Vyomadhvana avatara danganantaha. Vyomadhvana. Vyomadhvana avatara danganantaha. Listen again. Vyomadhvanavataradanganantaha. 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 Uttamam. I will again split the word and tell. Vyomadhvana avatarat anganantaha. These are the words in this. Vyomadhvana. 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 Avataradanganantaha. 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 Pitvata dukti ratha tasya gehat. Pitvata dukti ratha tasya gehat. Pitva tadukti ratha tasya gehat. Gatva bahissadma kavata guptam. Gatva bahissadma kavata guptam. Gatva bahissadma kavata guptam. Durvesha malochya sa yoga shaktya. Durvesha malochya sa yoga shaktya. Durvesha malochya sa yoga shaktya. Vyomadhvana avatara danganantaha. Vyomadhvana avatara danganantaha. Vyomadhvana avatara danganantaha.
उत्तमम् प्लीज रिपीट इट ट्वाइस पीत्वा तदुक्तिरथ तस्य गेहात् गत्वा बहिस्सत्मकवाटगुप्तम् दुर्वेशमालोच्य स योगशक्त्या यो माध्वनावातरदङ्गणान्तः पीत्वा तदुक्तिरथ तस्य गेहात् गत्वा बहिस्सत्मकवाटगुप्तम् दुर्वेशमालोच्य स योगशक्त्या यो माध्वनावातरदङ्गणान्तः धन्यवादाः So I will tell the meaning of the shloka and then I will tell all the shlokas we have learned today. Then the students can revise. So you can start raising your hands now. Then having taken in these words, listening to the words of the maid servants, he found that house and saw that the front door was locked. Seeing that he would be unable to enter, he took to the aerial route with his yogic powers and alighted inside Anganantaha. He, Shankaracharya, went inside the house of Mandana Mishra. Let us see what happens next in the next class. I will tell all the shlokas that we have learned today. Bhavadrishan darshanameva loke विशेषतोऽस्मिन् समये दुरापम् पुरार्जितैः पुण्यचयैः कथञ्चित् त्वमद्य मे दृष्टिपथं गतो भूः निर्व्याजकारुण्यमुहूर्तमात्रम् अत्र त्वया भाव्यमहन्तु यावत् योगीन्द्रहृत्पङ्कजभाग्यमेतत् त्यजाम्यसून्रूपमवेक्षमाणः इत्योचिवां समिममिद्धसुखप्रकाशम् ब्रह्मोपदिश्य बहिरन्तरपास्तमोऽहम् तन्वन्दयानिधिरसौ तरसा भ्रमार्गात् श्रीमण्डनस्य निलयम् स इयेष गन्तुम् अथ प्रतस्थे भगवान् प्रयागात् तं मण्डनम् पण्डितमाशु जेतुम् इच्छन् स्वसृत्या पुरमालुलोके माहिष्मतीं मण्डनमण्डितां सः प्रफुल्लराजीभवने विहारी तरङ्गरिङ्गत्कणशीकरार्द्रः रेवामरुत्कम्पितसालमालः श्रमापहृद्भाष्यकृतं सिषेवे तस्मिन् स विश्रम्य कृतान् हि कस्सन् खस्वस्तिकारोहणशालिनीने गच्छन्नसौ मण्डनपण्डितौ कः दासीस्तदीयाः सददर्श मार्गे कुत्रालयो मण्डनपण्डितस्येत्येताः सपप्रच्छजलाय गन्त्रीः ताश्चापि दृष्ट्वाद्भुतशङ्करन्तं सन्तोषवत्यो ददुरुत्तरं स्म स्वतः प्रमाणं परतः प्रमाणं कीराङ्गना यत्र गिरङ्गिरन्ति द्वारस्थनीरान्तरसन्निरुद्धाः जानीहि तन्मण्डनपण्डितौ कः फलप्रदं कर्म फलप्रदोजः कीराङ्गना यत्र गिरङ्गिरन्ति द्वारस्थनीरान्तरसन्निरुद्धाः जानीहि तन्मण्डनपण्डितौ कः जगद्ध्रुवं स्याज्जगदध्रुवं स्यात् कीराङ्गना यत्र गिरङ्गिरन्ति द्वारस्थनीडान्तरसन्निरुद्धाः जानीहि तन्मण्डनपण्डितौ कः पीत्वा तदुक्तीरथ तस्य गेहात् गत्वा बहिःसत्मकवाटगुप्तम् दुर्वेशमालोच्य स योगशक्त्या व्योमाध्वनावातरदङ्गणान्तः ओके आई कॉल आउट द नेम्स कार्तिकेयन् बी यज्ञेश
नमस्कार महोदय. नमस्ते. यू कैन टेल द 90 सेकंड श्लोक. भवादृशान् दर्शनमेव लोके विशेषतोऽस्मिन् समये दुरापं पुराजितैः पुण्यचयैः कथञ्चित् त्वमद्य मे दृष्टिपथङ्गतो भूः. उत्तमं. द फस्ट् लेटर् इट्स् द महाप्राण वास् नाट् टोल्ड् भवादृशम् अदर्वैस् इट् इस् करेक्ट् ओन्लि. Okay, and one more thing which I missed to tell, even while teaching, I think the shloka number 95, while teaching, I initially taught it as Tanmandanam, but it's actually Tammandanam is only correct. I think there was a Pathaveda where Tanmandanam is also there. So it will become Tat Mandanam and it is a Samasa and then it will become Tanmandanam. But here it is split, so Tammandanam, Tammandanam. So whatever I recited towards the end, together, that is the correct pronunciation. Sorry for not noticing it earlier. Okay, next, Nagashri. Can you please tell? Namaste. Yeah. Nirvyajakarunya muhurta matram atratvaya bhavyamahantu yavat योगींद्र हृत्पंकज भाग्यमेतत् त्यजाम्यसून् रूपमवेक्षमाणः. उत्तमम्. वन इंप्रूवमेंट दैट यू कैन हैव इज रूपमवेक्षमाणः. द क्ष दिस पर्टिकुलर लेटर यू कैन फोकस मोर ऑन द प्रोनंसिएशन ऑफ दैट लेटर. अदरवाइज इट वाज गुड. धन्यवादाः. भूषणी पीवी. भूषणी. नमस्ते महोदय. नमस्ते. 94 श्लोक. 94 न. या. इत्युचिवां समिममिद्धसुखप्रकाशं ब्रह्मोपदिश्य बहिरन्तरपास्तमोहं तन्वन्दया निधिरसौ तरसा भ्रमार्गात् श्रीमण्डनस्य निलयं सयिएष गन्तुम्. उत्तमम्. उत्तमम्. वेरि वेल् रिसैटेड्. धन्यवादाः. बालु अग्रहार. नमस्कारं महोदय. नमस्ते. अर्थ प्रतस्थे भगवान् प्रयागात् तं मण्डनं पण्डितमाशु चेतुं गच्छन् स्वसृत्या पुरमालुलोके माहिष्मतीं मण्डनमण्डितां सह. उत्तमम्. ऐ विल् रिपीट् अगेन्. सो दिस् इस् तं मण्डनम् इस् द रैट् प्रनौन्सियेशन् इन् दिस् श्लोक. अदर्वैस् इट् वास् वेल् वेल् रिसैटेड्. धन्यवादाः. Next, Lakshmi Bhushan. Prapulla. Namaskar, sir. Namaskar. Namaste. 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 Yes, yes. Please listen. Prapulla Rajivavane Vihari Taranga Ringat Kana Sika Raddaha Reva Marut Kampita Salamalaha Samapakritya Samapakrit भाष्य कृतं शिशे शिशेवे. उत्तमम्. उत्तमम्. वेरि वेल् रिसैटेड् महोदय. धन्यवादाः. श्यामला रामचन्द्रन्. नमस्कारः. नमस्ते. तस्मिन् स विश्रम्य कृतानि कस्सन् कस्वस्तिकारोहणशालिनीने गच्छन्नसौ मण्डन पण्डितौ कः दासीस्तदीया सददर्श मार्गे. उत्तमं. दासीस्तदीया स. सो हियर बिकॉज ऑफ द संधि विसर्ग स्ट्रेस. या. सकार विल बी देयर. सो तदीया स ददर्श. स्ट्रेस ऑन स इज रिक्वायर्ड. अपार्ट फ्रॉम दासीस्तदीया स ददर्श मार्गे. यस यस यस. वेल रिसाइटेड. धन्यवादाः.
So next, Uma Maheshwari. Ram Ram. Ram Ram Ram. Putralayo Mandana Panditasyetyeta Sappa Pratcha Jalaya Gantrihi Daschabi Drishtvat Buddha Shankarantam Santoshavatyo Dadurutaram. Okay. Drishtvadbhuta. So Drishtva, the Deedha is there. Drishtvadbhuta Shankarantam. Otherwise, it was well recited. Dhanyavadaha. Okay. Next, Shesha Enna. Shesha Enna, you're self muted. Namaste. Namaste. Swatah pramanam paratah pramanam Girangana yatra girangiranti Dvarastha nidantarasan niruddhaha Janihi tanmandana panditaukah. Uttamam, uttamam. Well recited. Dhanyavadaha. Pradeep, Hiremande. Haladam karma phala. Phalapradam. Phalapradam karma phalaprado. Phalaprado jaha kirangana yatra girangiranti. Dwarastha nidantara sanniruddhaha janihi tanmandana panditaukaha. Uttamam, uttamam. Well recited. Dhanyavadaha. Kiran Keshava. Kiran Keshava, you are self-muted. Namaste, Mahodaya. Namaste. Jagadruvam syad, jagadadruvam syad, kirangana yatra giram giranti, dvarastha nidantara sanniruddhaha, janihi tanmandana panditaukaha. Uttamam, well recited. Dhanyavadaha. Pragun. Ram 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 sir. Ram Ram Ram. Pitva tadukthiratha tasya gehat gatva bahissat. Gatva vahissatmakavata guptam durvesha malochya sa yoga shaktya vyomatvana vataradanganantaha. So two places you made a mistake. Pitva tadukti ratha dirgha is there, and again here also vyomatvana. So vyomadhvana vatara danganantaha. So these two places. So please correct. Can that. I repeat otherwise, them? Sir? Yes, you can repeat. Durvesha malochya sa yoga shaktya vyomadhvana vatara danganantaha. Uttamam, uttamam. Dhanyavadaha. Dhanyavad. Okay, so we have completed the revision of all the new shlokas that we learned today. So Ram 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 Sarvebhyaha, Dhanyavadaha. We'll meet again on next Wednesday. Bhavashankara Deshika Mesharanam. If you have any questions, queries, please write email to raghu.vyoma@gmail.com. All the class content, the slides, audio, and also the video will be uploaded onto the course page. You can check it from the course page. Also, it will be available on YouTube, the videos. So you can search for Shankara Digvijaya Sara on YouTube or Digvijaya Sara space Vyoma, etc. on YouTube, and you will be able to find the playlist. So from the first class, it is available on that. With that, we will wind up today's class. Dhanyavadaha. Ram Ram Ram.